श्रीगुरुभ्यो नमः। भासनाटकचक्रे अन्यतमं प्रतिमानाटकम् इदानीं वयं पठिष्यामः। तमिळ्भाषया वदामि अपेक्षितस्थले, संस्कृतभाषया प्राधान्येन वदामि। क्लेशो नास्ति किल? एकं क्षणम्, इदानीं स्क्रीन् शेर् कृत्वा प्रतिमानाटकम् ओपन् करोमि। अथ प्रथमोऽङ्कः। अङ्कः इति नाटकस्य आक्ट् इति यद् इङ्ग्लिश् भाषायां वदामः अङ्कशब्देन उच्यते। प्रतिमानाटकं श्रीरामस्य कथारूपेण वर्तते। नान्द्यन्ते ततः प्रविशति सूत्रधारः। नान्दी इति शब्दस्य मङ्गलकार्यम् इत्यर्थः। नान्दी इत्युक्तौ देवपूजा। अत्र भासनाटकं भासः इतरनाटककर्तॄणां प्राचीनः इति सर्वैः ज्ञायते। भासः कालिदासादीनामपि प्राचीनः। कालिदासादयः भासदृष्ट्या अर्वाचीनाः इति कथं ज्ञायते इत्युक्तौ सर्वे अन्ये नाटककर्तारः सूत्रधारमुखात् नान्दीं कुर्वन्ति। अर्थात् श्लोकः यः वर्तते नाटकस्य, सः मङ्गलश्लोकः उच्चार्यते, तदेव नान्दी इति उच्यते। नान्दी इति आरभ्य मङ्गलश्लोकं कथयन्ति इतरनाटककर्तारः। अयं तु नाटकात् प्राक् नाटकीयमङ्गलश्लोकः नाटकस्य मङ्गलश्लोकः इति उच्यते। ततः प्राक् नान्दी इति किञ्चित् काचन पूजापद्धतिः आसीद् वा न जानीमः। तद् समाप्य नान्दी अन्ते, नान्दी समाप्ति अनन्तरं, नान्दी समाप्तिसमये ततः प्रविशति इति आरभते। इदं ब्राकेट् मध्ये यदस्ति तत् ग्रन्थकर्तरा लिखिते। ततः प्रविशति, ततः अनन्तरं प्रविशति सूत्रधारः इति अस्ति किल? तेन इदं ज्ञायते नान्दी इति पृथगेव कश्चन कार्यविशेषः इति ज्ञायते। तथा च नान्द्यन्ते प्रविश्य सूत्रधारः इदं वदति, सूत्रधारः मङ्गलश्लोकं वदति। तत्र कालिदासः भासस्य नाम उद्धृतवान् अस्ति। ज्ञायते वा? मालविकाग्निमित्रम् इति कालिदासस्य आद्यं नाटकं। कालिदासः 3 नाटकानि रचितवान्। मालविकाग्निमित्रं, विक्रमोर्वशीयम्, अभिज्ञानशाकुन्तलम् इति 3 नाटकानि रचितवान्। तत्र मालविकाग्निमित्रं तस्य आद्यं नाटकं। तत्र एवम् एकः सूत्रधारः नटी इति द्वयोः मध्ये, अथवा सूत्रधारः आगच्छति, कश्चन सामाजिकः पृच्छति इतिवत् डैलाग् भवति। अवगतं किल? सामाजिकः अद्य किं नाटकं भविष्यति इति पृच्छति, सूत्रधारः तस्य उत्तरं ददाति। एवमपि भवति, डैलाग् एव भवति, तत् स्क्रिप्टेड् एव, यदृच्छया न जायते। सामाजिकः यदृच्छया तु न प्रष्टुं शक्नोति। तत्र किं नाटकम् अत्र अभिनीयते इति सः पृच्छति। सूत्रधारः वदति कालिदासविरचितं मालविकाग्निमित्रम् इति सः वदति। तदानीं सः वदति प्रसिद्धकवितल्लजानां भाससौमिल्लकविपुत्रादीनां कृतिषु सतीषु किमयं कालिदासो नाम नूतनः इति सः सामाजिकः वदति। कालिदासस्य एव स्क्रिप्ट्, तथापि सामाजिकः एवं वदति। तदानीं कालिदासः वदति, कालिदासः न सूत्रधारः, सूत्रधारमुखात् कालिदासः वदति, पुराणमित्येव न साधु सर्वं, पुराणमित्येव न साधु सर्वं, सर्वं पुराणमिति कृत्वा साधु इति न चापि काव्यं नवमित्यवद्यम्, अवद्यं नाम निन्दार्हं, नवम् इति कृत्वा काव्यं किञ्चित् अवद्यं निन्दार्हम् इत्यपि न। सन्तः परीक्ष्य अन्यतरत् भजन्ते। सन्तः किं कुर्वन्ति? परीक्ष्य अन्यतरत् भजन्ते। पुराणमपि दुष्टं चेत् त्यजन्ति, नवीनमपि दुष्टं चेत् त्यजन्ति, शिष्टं चेत् स्वीकुर्वन्ति। सन्तः परीक्ष्य अन्यतरत् भजन्ते। अन्यतरत् नाम दुष्टं शिष्टं च इति अन्यतरत्, अनयोः द्वयोः सकाशात् एकम् अन्यतरत् भजन्ते। मूढः परप्रत्ययनेय बुद्धिः। मूढः एव वदति पुरातनकाले सम्यक् आसीत् सर्वम्, इदानीन्तनजनाः किमपि न जानन्ति इति सामान्यतः वयमपि वदामः किल। तेषु दिनेषु म्यूसिक् इत्युक्तौ तथा आसीत्, इदानीं किं सङ्गीतमेव सम्यक् न इत्यादिकं नास्ति।
इदानीमपि समीचीनगायकाः गायिकाः वा वाद्यकाः भवन्ति एव, पुरातनकालेपि आसन्नेव इति मूढाः एव एवं भवन्ति इति। मूढः परप्रत्ययनेयबुद्धिः। परप्रत्ययः नाम अन्यस्य अभिप्रायेण स्वबुद्धिमपि सः नयति। परप्रत्ययनेयबुद्धिः, अन्यस्य अभिप्रायः अस्य बुद्धिं नयति इति परप्रत्ययनेयबुद्धिः मूढः भवति इति कालिदासः वदति। कुत्र? स्वकीयनाटके। तस्य कोऽर्थः? कालिदासः यदा नाटकं रचयितुम् आरब्धवान् तदानीं तस्यापि भयमासीत्। किं? भासनाटकं सौमिल्लकविपुत्र इति त्रयाणां नाम उद्धृतं। सौमिल्लकविपुत्रादीनां नाटकं तु इदानीम् अस्माभिः न लभ्यते। भासनाटकं तु 50 वा 100 वत्सरेभ्यः प्राक् गणपतिमहोदयः इति कश्चन केरळे महापण्डितः, सः किम् अनन्तपद्मनाभ किं क्षेत्रमस्ति किल तिरुवनन्तपुरे, तत्र मातृकाग्रन्थालयः वर्तते, मैनुस्क्रिप्ट् लैब्ररी। तत्र कथञ्चित् तत्र वा कुत्रचित् लब्धवान्। 13 नाटकानि उपलभ्यन्ते भासनाटकत्वेन। शैली इत्यादिकं दृष्ट्वा नान्द्यन्ते इति आरभ्यते इत्यादि शैली दर्शनेन भासनाटकम् इति ज्ञातुं शक्यते इति निश्चितमस्ति। तथा च कालिदासः महाकविः इति वयं सर्वे विश्वसिमः किल, तस्यैव भासस्य उपरि भयं। कुतः? तत्पूर्वजाः बहु समीचीनं नाटकं रचितवन्तः सन्ति, अस्माकं नाटकं हिट् भवेद्वा न वा इति तस्य भयमासीत्। अतः सन्तः परीक्षा इति आडियन्स् उपरि साधुबुद्धिं आरोप्य एते आरम्भे एव जड्ज् न करिष्यन्ति, नाटकं दृष्ट्वा वदन्ति इति वक्तुं, तथा कालिदासस्य परिस्थितिः चेत् कथं भासः कीदृशः आसीत् इति पश्यन्तु। अस्तु, सूत्रधारः सीताभवः इदं सर्वम् अवगतं वा? मया तमिळ्भाषया वक्तव्यं नास्ति। अस्तु, तर्हि अयं पाठावलिः संस्कृते एव भविष्यति। मया न निर्णीतं कस्यां भाषायां भवतु इति। सीताभवः पातु सुमन्त्रतुष्टः सुग्रीवरामः सह लक्ष्मणश्च यो रावणार्यप्रतिमश्च देव्याः विभीषणात्मा भरतोऽनुसर्गम् इति मङ्गलश्लोकः। सीताभवः पातु, सीताभवः इति रामस्य नाम। एकं क्षणम्, अहं व्याख्यानं पश्यामि। रावणारिः इति अस्ति किल, एकं क्षणं। तत्र भासनाटकेषु किं कः विशेषः इत्युक्तौ, मङ्गलश्लोके नाटकीयमुख्यकथापात्राणि सर्वाणि अपि नाम्ना उल्लिख्यन्ते, किन्तु श्लोकस्य अन्यः अर्थोऽपि भवति। सीताभवः पातु, पौरुष्यसूत्रधारः सीताभवः, सीतायाः स्वनाम ख्यातायाः जनकदुहितुः भवः क्षेमः, भवशब्देन क्षेमः इति। सीतायाः क्षेमरूपी भगवान् अस्ति, एवं किल, रामः। सीताभवः पातु, पातु नाम रक्षतु इति। सुमन्त्रतुष्टः, सुष्ठु मन्त्रालोचनम् इत्युक्तौ मन्त्रणं, समीचीनमन्त्रणेनैव सः तुष्यति रामः। दौर्मन्त्र्यात् नृपतिः न तुष्यति, दौर्मन्त्र्यान् नृपतिर्विनश्यति इत्यपि एकः श्लोकः अस्ति कुत्र, नीतिशतके। अतः समीचीनमन्त्रालोचनेन सः तुष्टो भवति। यथा जाबालिः समीचीनम् आलोचनं न दत्तवान्, तेन रामः न सन्तुष्टः, अतः सुमन्त्रेण तुष्टः भवति इति सुमन्त्रतुष्टः। अवगतं वा? कथापात्रविषये सुमन्त्रः एकः कथापात्रं, सीता इति अन्यत् कथापात्रम्। अवगतं वा? सुग्रीवरामः, रामः सर्वाङ्गसुन्दरः, ग्रीवायामपि सुन्दर एव, सुष्ठु ग्रीवा यस्य सः, तादृशः सुग्रीवरामः। कथापात्रे सुग्रीवः इति कश्चन आगमिष्यत्येव। सः लक्ष्मणश्च, सः लक्ष्मणः लक्ष्मणसहितः, लक्ष्मणः लक्ष्मणरूपेण उक्तः। सीता सुमन्त्र सुग्रीवाणां रामपरतया शब्दः कृतः, किन्तु इळय पेरुमाळ् कृते तथा नास्ति। सः लक्ष्मणः लक्ष्मणसहितः तावदेव उक्तम्। यो रावणारि अप्रतिमश्च, यः रावणारि, रावणारिः, रावणोऽपि रावणरूपेणैव आनीतः, रावणशब्दस्यापि रामरूपेण अर्थवर्णने प्रयत्नः न कृतः ज्ञायते। यत् श्लोकः कर्तव्यः तावदेव, तद् भवतु, अत्र तु तथा न कृतं। यः रावणारि अप्रतिमः,
अप्रतिमः नाम तस्य प्रतिमा एव नास्ति, प्रतिमा नाम सादृश्यमेव नास्ति, अप्रतिमः। अवगतं वा? यस्य उपमानमेव नास्ति इति अप्रतिमः। रावणस्य अरिः, अरिः नाम शत्रुः, यः रावणशत्रुः इत्युक्ते रावणसंहारकः, अथ च अत एव अप्रतिमः। रावणस्य अन्येन केनापि मारणं न सम्भवति किल, अतः अप्रतिमः। यो रावणारिः अप्रतिमश्च देव्याः, देव्याः अप्रतिमश्च इति, देव्या इति अस्ति किल, न देव्या पातु इत्यन्वयः वा कथम् इति चिन्तयामः। प्रतिमा शब्दस्य प्रसिद्धं मूर्तिवाचकं तथापि सरोरुहं तस्य अस्तु। देव्या सीतया सहितः इति अन्वयः। सीतया सह पातु, सह इति सर्वदा भवेत् इति निर्बन्धो नास्ति। लक्ष्मणेन रामः गतः इति उच्यते चेत् तत्र करणे तृतीया लक्ष्मणेन सह इति, तत् उपपदं सर्वदा भवेत् इति निर्बन्धो नास्ति। अतः देव्या इति तृतीया, अतः केवलं पेरुमाळ् पातु इति न, पिराटि अपि पातु इत्येव तत्र स्वीकृतं। देव्या पातु, अप्रतिमः देव्या सह, विभीषणात्मा, भीषणं, भीषणं नाम भयं, विभीषणः भयरहितः आत्मा यस्य इत्युक्ते भयरहितस्वरूपः। अवगतं वा? निर्भयस्वरूपः विभीषणात्मा। तत् शरणागतानामपि भीषणं किमपि नास्ति। विगतं भीषणं यस्य, विगतं भीषणं यस्मिन्, तस्मिन् आत्माभे स्वसदृशे स्वसुखदुःखे इति तात्पर्यम्। अत्र व्याख्याता अन्यादृशं कृतवान्, किन्तु एवं भवतु, विभीषणात्मा नाम विगतं भीषणं यस्मात् सः विभीषणः, स एव आत्मा नाम विभीषणरूपः, विभीषणस्वरूपः इति। स्वरूप इति शब्दे आत्मा इति उच्यते किल, स्वरूप इति शब्दे आत्मा इति उच्यते। शान्तात्मा, शान्तस्वरूपी इत्यर्थः। शान्तात्मा, शुद्धात्मा, शुद्धस्वरूपः इत्यर्थे एवमुच्यते खलु विभीषणात्मा इति। व्याख्यात्रा किं कृतं, विभीषणः भक्तः, विभीषणः एव तस्य आत्मा, भक्तः एव भगवतः आत्मा। कुतः? आत्मनः सुखम् आत्मनः दुःखं च आत्मना इष्यते नेष्यते च, इष्यते द्विष्यते च, एवं किल। आत्मनः सुखम् आत्मना इष्यते, आत्मनः कृते दुःखं यत् तत् आत्मना नेष्यते। स्वस्य सुखं दुःखं च, स्वस्य सुखम् इच्छामः, स्वस्य दुःखं नेच्छामः, यथा तथैव विभीषणस्य सुखं भक्तस्य शरणागतस्य सुखं दुःखं च सः स्वसुखदुःखत्वेन अभिमन्यते किल। विभीषणस्य दुःखं स्वदुःखरूपेण सः मनुते, विभीषणस्य सुखं स्वसुखरूपेण सः स्वीकरोति इति। तेन किं ज्ञायते, विभीषणात्मा अस्य आत्मा इति अन्यो न। सर्वत्र इदं स्मर्तव्यं, वाल्मीकिनापि रामस्य सुहृद्यः सः स मम आत्मसमस्सखा इति गुहस्य विषये उच्यते किल। तद्वत् आत्मा विभीषणात्मा इति रीत्या उभयत्र रामस्य आत्मसमस्सखा इति वाल्मीकिः एकवारं वदति, भगवान् अपि वदति समम आत्मसखा इति। सत्यं सत्यं उच्यते, सत्यं। तथा च किम् अस्ति, विभीषणात्मा इति द्विविधं व्याख्यानं सम्पत्स्यते अत्र। भयरहितस्वरूपः इति विभीषण आत्मा इत्युक्तौ शरणागतस्य स्वसमानरीत्या शरणागतस्य विषये अपि चिन्तनं भगवता क्रियते इत्यपि एकं लभ्यते। एकं क्षणं। विभीषणात्मा भरतोऽनुसर्गं, भरतः नाम अनुरक्तः च अस्ति इति पदम् अध्याहार्यं। भरतः अस्ति इति स्वीकर्तव्यम्। अनुसर्गं, अनुसर्गं पातु, प्रतिसर्गं नाम प्रतिघट्टम् अस्माकं जीवनेपि सर्गरूपेण भवति किल। प्रति असकृत् बहुवारम् अस्मान् पातु इत्यर्थे। पातु भीषणात्मा भरतोऽनुसर्गम्। अनुसर्गम् इत्यस्य अन्यः अर्थः अस्ति वा इति अनन्तरम् आलोचयामः।
तथा च श्लोकः सर्वांशेन अस्माभिः गृहीतः। पातु इति प्रार्थनारूपः मङ्गलश्लोकः। पातु पातात् पातां पातु नमस्कारः। आशीर्नमस्क्रिया वस्तुनिर्देशो वापि तन्मुखम् इति प्रसिद्धम्। आशीर्वादरूपः मङ्गलं भवति, मङ्गलम् आशीर्वादरूपं भवति, अथवा ग्रन्थारम्भः काव्यमुखं काव्यारम्भः आशीर्वादरूपेण वा नमस्काररूपेण वा वस्तुनिर्देशरूपेण वा भवेत् इति अस्ति। अत्र नमस्काररूपेण इति वक्तुं शक्यते। कुतः वः इति शब्दः अस्ति चेत् युष्मान् पातु, वः युष्मान् इत्यादि अस्ति चेत् आशीर्वादरूपः इत्यर्थः। नः इति अस्ति चेत् अस्मान् नः इति अस्ति चेत् नमस्कारात्मकम् इति वक्तुं शक्यते। अत्र द्वयमपि नास्ति, तथापि नमस्काररूपेण इति स्वीकुर्मः। कुतः अत्र भगवान् खलु स्तूयते। तथा च कथापात्राणामपि परिचयः, मुख्यकथापात्राणां परिचयोऽपि जातः। सीता, सुमन्त्रः, सुग्रीवः, रामः, लक्ष्मणः, रावणः, प्रतिमा अपि अत्र आनीता। प्रतिमा इत्युक्तौ विग्रहः खलु, प्रतिमा इत्युक्तौ स्टाच्यू, तदपि कथापात्ररूपेण अत्र आगच्छति। प्रतिमायाः अपि किञ्चित् मुख्यमस्ति, प्रतिमानाटके तदेव खलु मुख्यं, तद् आगच्छति इति। विभीषणः, भरतः मुख्यं कथापात्रम्। एवं तत्र कथापात्राणां नामानि अपि तद्व्याजेन आनीयन्ते। अयं भासस्य शैली, इयं शैली अस्ति। जातं वा? सीता भवः पातु सुमन्त्रतुष्टः, इदम् उक्त्वा प्रतिदिनम् आरभामहे। सीता भवः पातु सुमन्त्रतुष्टः, सुग्रीवरामः सह लक्ष्मणश्च, यो रावणार्यप्रतिमश्च देव्या तृतीया एव देव्या विभीषणात्मा भरतोऽनुसर्गम् नेपथ्याभिमुखम् अवलोक्य इति अस्ति। नेपथ्याभिमुखं, नेपथ्यं वयं जानीमः, नेपथ्यं न जानन्ति भवन्तः। नेपथ्यं नाम तत्र इदं फ्रंट स्क्रीन्। नेपथ्यशब्देन त्रयः अर्थाः उच्यन्ते नाटकपरिभाषायामेव। नेपथ्यं मेकअप, अत्र अलङ्करणमपि नेपथ्यम् इति उच्यते। बैक् ड्राप् स्क्रीन् अस्ति किल, बैक् ड्राप्, तदपि नेपथ्यम् इति उच्यते। नेपथ्यम् इत्युक्तौ सामान्यतः पुरतः यत् स्क्रीन् अस्ति तद् स्क्रीन् अपि नेपथ्यशब्देन उच्यते। तद् नेपथ्यम् ओपन् भवति, इदानीम् ओपन् भवति। नेपथ्याभिमुखम् अवलोक्य, नेपथ्यं दृष्ट्वा अथवा बैक् ड्राप् स्क्रीन् दृष्ट्वा इत्युक्तौ साक्षात् दर्शनं न भवति, एवं सः न तिष्ठति, दृष्ट्वा एवमेव वदति। नाटके सा शैली भवति। अर्थात् कथापात्रम्, अहम् अत्र अस्मि, पार्श्वे कथापात्रम् अस्ति इत्युक्तौ अहम् एनं दृष्ट्वा न वदामि, एकवारम् एनं दृष्ट्वा जनान् दृष्ट्वैव वदामि। प्रथमपर्याये तं दृश्य पश्यामः चेत् जनाः अवगच्छन्ति अस्य निकटे भाषणं करोति। बहूनि कथापात्राणि सन्ति चेदपि एवं भवति। तत्र द्वितीयकथापात्रम् अग्रिमस्तरे अस्ति इति चिन्तयामः, तदानीम् अयम् एनं दृष्ट्वा भाषणं कृत्वा एवम् आगच्छति, शनैः अयम् एवम् आगच्छति, तत्र दृष्ट्वा वदति। अनन्तरं मध्ये स्थितः अत्र दृष्ट्वा च एवं वदति। सामान्यतः हस्तम् एवं प्रकटयति। तेन किं ज्ञायते, वामभागे विद्यमानकथापात्रेण सह भाषणं करोति। एवं करोति चेत् एकवारं तं दृष्ट्वा जनान् दृष्ट्वा एव भाषते, तदानीं जनाः अवगच्छन्ति दक्षिणभागे विद्यमानकथापात्रेण सह कथापात्रम् उद्दिश्य सः भाषते इति। एवम् अस्ति तत्र नाटक किमस्ति, नाटकसम्प्रदायः इति किञ्चित् वर्तते। नेपथ्याभिमुखम् अवलोक्य आर्ये इतस्तावत्, आर्ये मेडम्, आर्यः आर्या, तत्र आर्ये इति भवति। आर्ये इतस्तावत्, इतस्तावत् इति नाटकशैली। अत्र आगच्छतु इत्यर्थः। अवगतं वा? इतस्तावत्, तावदेव भवति। तावत् नाम अन्दळव्, दट् मच्। इतः फ्रम् हियर् दट् मच् इति न मिलित्वा एकं फ्रेस्, इतस्तावत्। కొంచెం ఇంక వాంగళ इति अस्माभिः तमिळ् भाषया उच्यते किल। కొంచెం नाम किं, हस्तः प्रेषणीयः इति वा, नास्ति किल। तत् अलङ्काररूपेण एवम् उच्यते, ఇంక కొంచెం వాంగళం। తెలుగు భాషायाम् ఒక్కసారి రండి इति वदति। ఒక్కసారి इत्युक्तौ एकवारम् आगन्तव्यं, बहुवारं भवान् आह्वयति चेत् आगच्छामि इति तथा न, तद् वाक्यालङ्कारः। इतस्तावत्, इतस्तावत् इत्युक्तौ बहु गौरवपूर्वकं
कस्यचित् आगमनं प्रार्थ्यते चेत् சித்த இங்க வாங்கல சித்த இருந்துட்டு போயிடலாமா तथा न यावत् तस्य कार्यं समाप्यते तावत् आगन्तव्यम् इत्येव इतस्तावत् किञ्चित् अत्र आगच्छतु इति प्रार्थना आर्ये इतस्तावत् प्रविश्य नटी नटी प्रविशति नटः नटी इति सूत्रधारेण सह नाटकस्य किञ्चित् प्रीफेस् दातुम् इत्युक्ते जनानां वार्म् अप् कर्तव्यं किल अद्य किं भविष्यति इति तत् कदाचित् सामाजिकः आगच्छति कदाचित् नटः कदाचित् नटी एते सर्वे आगच्छन्ति इदं सीता भवः पातु इति श्लोकं नाट्य मध्ये वा आनन्दभैरवी मध्ये वा एवम् उक्त्वा ओपनिङ्ग् कर्तुं शक्यते सूत्रधारः वदति किल एवम् आरभ्य कर्तुं शक्नोति अहं तावत् गानं न जानामि भवन्तः कर्तुं शक्नुवन्ति अयं कर्तुं शक्नुयात् अस्तु आर्य प्रविश्य नटी आर्य इयमस्मि इयम् अस्मि तदस्ति किल तत् प्राकृतं ब्राकेट् मध्ये यदस्ति तत् प्राकृतं तत्काले स्त्री कथापात्रम् अथवा सामान्य कथापात्रं नीच कथापात्राणि किं तस्यां भाषायां प्राकृतभाषायां प्राकृतमिति संस्कृतस्य लोकल् अस्माकं तमिळ् इत्यपि वक्तुं शक्यते सामान्यतः सभ्यभाषा इति यथा बाहुबली भवन्तः पश्यन्ति चेत् अहम् इदम् उदाहरणरूपेण कट्टप्पा बाहुबली यां भाषां वदति बाहुबली वा राजमाता वा एते यां भाषां वदन्ति तां भाषां सः न वदति कट्टप्पा इति कथापात्रम् अस्ति किल सः बहु कोलोकियल् वदति तमिळ् भाषया तत् चित्रं दृश्यते चेत् ज्ञायते என்னங்க இதெல்லாம் போய் இங்க கொஞ்சம் உட்காருங்க सट्रे इंग अमरुंगल् इत्येव ते वदन्ति तद्वत् लोकल् भाषा आर्ये आर्य इयमस्मि किमर्थमिति न ज्ञायते नाम तत् नेचुरल् भवति नाम संस्कृतेन सर्वे न भाषन्ते संस्कृतम् अवगच्छन्ति किन्तु ये संस्कृतं न भाषन्ते अस्तु इदानीं सामान्यतः मार्गे कश्चन सामान्यः वर्तते यः क्वचै भाषां इत्युक्तौ किञ्चित् प्राकृतां भाषां वदति सः संस्कृतं न वदति किल समीचीन नाम तत् आड् भवति अतः एव तत् यथा तथं नेचुरल् भवेत् इति कृत्वा प्राकृतभाषायामेव नाटकं लिखन्ति आर्य इयमस्मि सूत्रधारः आर्ये इममेव इदानीं शरत्कालम् अधिकृत्य गीयतां तावत् नटी आगता चेत् नटी गानं कुर्यात् शरत्कालम् अधिकृत्य गीयतां तावत् किञ्चित् शरत्कालम् अधिकृत्य गानं कुरु इति तदा इत्युक्तौ कथापात्राणि यदा सिद्धतां कुर्वन्तः सन्ति तदानीं किञ्चित् एण्टर्टैन्मेण्ट् अपेक्षितम् अतः मेन् कार्यक्रमात् प्राक् किञ्चिदिव गानं किञ्चित् भवति अनन्तरं नाटकम् आरभ्यते अतः किञ्चित् सङ्गीतं योजयति सीता भवः पातु इत्यपि एकं सङ्गीतं नटी आर्य तथा आर्य सर् तथा तथैव करोमि इति उक्त्वा गायति गायति गानं किम् इति न लिखितम् अतः एकं शरत्कालगानं तत्र कर्तुं शक्यते शरत्कालम् अधिकृत्य शरद् ऋतुः कथमस्ति इति कुत्रचित् स्वीकृत्य गातुं शक्यते अस्मिन् अल्ल सूत्रधारः वदति इदं लिरिक्स् ददाति अस्मिन् हि काले तथा करोमि इति सा उक्तवती किल इदानीं सः अस्मिन् हि काले चरति पुलिनेषु हंसी काशांशुकवासिनी सुसंहृष्टा नेपथ्ये आर्य आर्य सूत्रधारः भवतु विज्ञातम् आकर्ण्य मुदिता नरेन्द्रभवने त्वरिता प्रतिहाररक्षीव चरति पुलिनेषु हंसी हंसी नाम स्त्री हंसपक्षी पुलिनेषु पुलिनेषु नाम तीरेषु यमुनापुलिनं यमुनातीरम् तत्र चरति कीदृशी हंसी काशांशुकवासिनी काश अंशुक अंशुक नाम सिल्क् काशांशुक काशशब्दस्य कोऽर्थः काशांशुकवासिनी सुसंहृष्टाः काशपुष्पप्रकाशा इति अस्ति काशांशुः काशपुष्पं तद् वासिनी न काशपुष्पप्रकाशा वदामि वदामि तथा न अंशुक इति सिल्क् अपि अस्ति जलनिवासिनी इति अर्थं कृतवान् व्याख्याता मया किम् अवगम्यते काशांशुक काशपुष्पमेव अंशुकरूपेण
धरन्ति इत्युक्तौ काशां जले काशपुष्पाणि यानि सन्ति तानि हंस्याः उपरि सन्ति इति चिन्तयामः। पुष्पविशेषः कः पुष्पः किं पुष्पम् इति न जानामि। कश्चन पुष्पविशेषः तद् वासिनी तद् वस्त्ररूपेण अंशुकवस्त्ररूपेण धारयन्ती सुसंहृष्टा चरति। सुसंहृष्टा नाम अतीव सन्तोषेण आनन्देन चरति इति। तन्मध्ये नेपथ्ये नाम बैक्ग्रौण्ड् स्क्रीन् तत्र आर्या इति कश्चन आह्वयति। सार् इति अर्थः। नाम आर्या इत्यस्य सान्ड्रोन् इति लिटरल् तमिळ् भाषया ट्रान्स्लेशन् कर्तुं शक्यते। अय्य इति भवति। तमिळ् भाषायामपि आर्या इति अय्य इति एव अस्ति तत् प्राकृतं। तत्र आकर्ण्य इति भवति। आकर्ण्य नाम एवं सूत्रधारः कश्चन शब्दः नेपथ्ये नाम स्क्रीन् बैक्ड्राप् पृष्ठतः कश्चन कूजति तदानीम् एवं कृत्वा सूत्रधारः भवतु विज्ञातं ज्ञातं किम् इति ज्ञातं। मध्ये जनाः अपि पृच्छन्ति किल किं मध्ये सः गातुम् आरब्धवान् चरति पुलिनेषु मध्ये कश्चन शब्दः अन्यः कूजति किं जातमिति सः तदर्थम् एवम् आकर्ण्य वदति भवतु विज्ञातं मया ज्ञातं किं मुदिता नरेन्द्रभवने त्वरिता प्रतिहाररक्षी इव। नरेन्द्रभवने राजभवने नरेन्द्रः राजा तत्र मुदिता सन्तुष्टा मोदः सन्तोषः मोदः प्रमोद आनन्दः त्वरिता नाम अति शीघ्रं गच्छन्ति शीघ्रगामिनी त्वरिता विरैगिन्द्रवळाग इति तमिळ् भाषायाम् अर्थः। का इव प्रतिहाररक्षी इव। प्रतिहारः नाम किम् उच्यते द्वारं। प्रतिहारः नाम वेटिंग प्लेस नाम राजभवने सर्वेपि न प्रविशन्ति लाबिवत् तत्र काचन गार्डियन् भवति कश्चन भवति प्रतिहाररक्षकः भवति कदाचित् प्रतिहाररक्षी अपि भवति तत्र सेक्यूरिटी गार्ड काचन वर्तते प्रतिहाररक्षी इति तस्याः नाम। तत् अत्र स्त्रीपात्रम् इति ज्ञायते। प्रतिहाररक्षकः सामान्यतः भवति भटः। प्रतिहाररक्षैव इति वयं परिवर्तयामः। नाटकं वयं कुर्मः चेत् कदाचित् स्त्रीपात्रं बहु न लभ्यते प्रतिहाररक्षैव इति किञ्चित् क्रियते। सामान्यतः प्रतिहाररक्षी अपि भवति। अत्र नाटके तु एवं कविना एवमेव कृतं। कश्चन लाबी मध्ये गार्ड् काचन सेक्यूरिटी रूपेण भविष्यति तद्वत् इति वदति। मुदिता नरेन्द्रभवने त्वरिता प्रतिहाररक्षी इव हंसी चरति इति अन्वयः। कथमिव हंसी चरति नरेन्द्रभवने प्रतिहाररक्षी मुदिता सन्तोषेण आनन्देन सह त्वरिता बहुशीघ्रं यथा प्रतिहाररक्षी गच्छति चरति सञ्चरति तदिव इव इति शब्दः अस्ति किल तद्वत् पुलिनेषु नदीतीरेषु हंसी काशांशुकवासिनी सुसंहृष्टा चरति इति अन्वयः। अवगतं वा? एकः श्लोकः अयं मध्ये किञ्चित् अन्यत् डैलाग् आगतम्। आर्यावृत्ते अयं श्लोकः वर्तते। चरति पुलिनेषु हंसी काशांशुकवासिनी सुसंहृष्टा मुदिता नरेन्द्रभवने त्वरिता प्रतिहाररक्षी इव इति। इदमपि किञ्चित् गानेन उच्यते। द्वितीयपादं तु गानेन उच्यते चेत् सम्यक् न भवति। अतः अस्तु इदानीं प्रतिहाररक्षी आगता। तथा च प्रतिहाररक्षी या वर्तते प्रतिहाररक्षी इति पुल्लिङ्गपरतयापि शब्दः भवेद्वा इत्यपि चिन्तनीयं। तत् पश्यामः। परन्तु यदि प्रतिहाररक्षी पुल्लिङ्गः रक्षकः स्यात् तस्य किं सदृशं तस्य रक्षिन् इति शब्दः भवेद्वा न ज्ञायते। पश्यामः। अन्यदपि त्वरित मुदिता इति अस्ति। मुदिता इत्युक्तौ रामपट्टाभिषेकः उद्घोषितः। अतः सर्वेषां पौरजानपदां मुदिताः भवन्ति किल। अतः प्रतिहाररक्षी अपि मुदिता एव भविष्यति। हंसस्य सादृश्यम् अत एव उच्यते। अतः हंस्याः सादृश्यम् उक्तं किल। अतः प्रतिहाररक्षी इति स्त्रीपात्रमेव। पुल्लिङ्गशब्दः भवेद्वा इति न ज्ञायते। पृष्ट्वा वदामि महोदयस्य निकटे। निष्क्रान्तौ तथा च प्रतिहाररक्षी तत्र मञ्जे प्रविशति। अवगतं वा? इदानीं सूत्रधारः नटी च निष्क्रान्तौ बहिर्गतौ। तर्हि जनाः अवगतवन्तः प्रतिहाररक्षी काचन मञ्चे प्रविशति। या सन्तुष्टहृदया भवति
सा किञ्चित् वदति इदानीं सा टेक् ओवर् करिष्यति इतः परं सा चालयिष्यति अतः सूत्रधारस्य नट्याः च पात्रं समाप्तं ते गतवन्तः निष्क्रान्तौ निष्क्रान्तौ न बहिर्गतवन्तौ इदमेव स्थापना इति उच्यते प्रविश्य प्रतिहारी आर्य धनं दातव्यम् आर्य कैः काञ्चुकीयानां सन्निहितः एवमेव अस्ति किल काञ्चुकीयानां कैः सन्निहितः काञ्चुकीयानां वदामि काञ्चुकीयः भवती अयमस्मि किं क्रियताम् काञ्चुकीयानां सन्निहितः इति प्रश्नः काञ्चुकीयः नाम कश्चन कथापात्रविशेषः सः वृद्धः भवति तदर्थम् एकः श्लोकमपि अस्ति अन्तःपुरचरो वृद्धः अर्थात् काञ्चुकीयः कञ्चुकं धरति अन्य भटाः कञ्चुकं धरन्ति वा न कवचं धरन्ति कञ्चुकं नाम इदं शर्ट् काञ्चुकीयः कवच धारी न भवति केवलं कञ्चुकमेव धरति अन्ये भटाः कञ्चुकस्य उपरि कवचमपि धरन्ति राजा कदाचित् कञ्चुकमेव धरति कदाचित् न धरत्यपि कञ्चुकं विनैव सः केवलम् अङ्गवस्त्रेण अपि राजा प्रविशति किन्तु काञ्चुकीयः इति वृद्धः कथापात्रविशेषः सः काञ्चुकीयः सः अन्तःपुरपर्यन्तं तस्य कोऽपि भटः न तं स्थापयति मध्ये तस्य ओपन् गतिः भवति सर्वत्र सर्वत्र सः स्वेच्छया गन्तुं शक्नोति आगन्तुं शक्नोति देव्याः निकटे भाषते राजस्य निकटे राज्ञः निकटेपि भाषते तस्य स्वातन्त्र्यं बहु भवति कश्चन वृद्धकथापात्रमिति उच्यते अन्तःपुरचरो वृद्धः इति कश्चन श्लोकः आरभ्यते कञ्चुकीलक्षणम् इति उच्यते तदनन्तरं भवन्तः दृष्ट्वा वदन्तु मया न स्मर्यते कैः काञ्चुकीयानां सन्निहितः इति सा पृच्छति काञ्चुकीयानां मध्ये काञ्चुकीयाः बहवः स्युः महाचक्रवर्ती चेत् तत्र बहवः राजानः तस्य समीपे भवने भवेयुः एवं रीत्या तत्र इदानीं तिस्रः पत्न्यः सन्ति अस्य चक्रवर्तिनः इदानीं यः नाटके यः चक्रवर्ती अस्ति तस्य तिस्रः पत्न्यः सन्ति किल अतः बहवः काञ्चुकीयाः भवेयुः बहवः अपि भवेयुः नाम प्रति इदं कश्चन कर्मकरः अपेक्षितः प्रतिभवनम् अत्र तु बहूनि भवनानि कोपार्थम् एकं भवनम् इति अस्ति किल कोपं प्राप्तुम् एकं भवनम् अस्ति इति चेत् तत्र बहवः कञ्चुकीयाः तत्तत् पदे नियुक्ताः अपि स्युः तत्र कञ्चुकीयानां मध्ये कैः सन्निहितः इह समीपे सन्निहितः नाम समीपे विद्यमानः कः अस्ति इति सा पृच्छति अवगतं वा कैः कञ्चुकीयानां सन्निहितः कञ्चुकीयानाम् इह सन्निहितः कः इति प्रतिहारी पृच्छति सा सेक्यूरिटी हेड् भवति सा पृच्छति कैः कञ्चुकीयानां सन्निहितः इति पृच्छति कैः यारङ्गे கஞ்சுகி கிம் கஞ்சுகியானாம் கஞ்சுகிகளுக்குள் அருகில் இருப்பவர் யார் யாரங்கே இது पृच्छति चेत् कश्चन काञ्चुकीयः शनैः आगत्य वद पृच्छति किं कर्तव्यम् इति पृच्छति किल तद्वत् आर्य कैः कञ्चुकीयानां सन्निहितः काञ्चुकीयः आगच्छति भवती भवती अयमस्मि भवती भवत्यो भवत्यः इत्यस्य सम्बोधनप्रथमः भवती भवती अयमस्मि अत्र आगतः अयमस्मि नाम अहम् आगतः इत्येव अर्थः अयमस्मि अहमस्मि किं क्रियतां किं कर्तव्यम् इति सः प्रविश्य प्रार्थयते इदानीं स्टेज् मध्ये कथापात्रद्वयं मञ्चे कथापात्रद्वयमस्ति एका तावत् प्रतिहारी न एवं प्रतिहाररक्षी अन्यः काञ्चुकीयः काञ्चुकीयः वदति किं क्रियतां प्रतिहारी आर्य महाराजः देवासुरसङ्ग्रामेषु अप्रतिहतमहारथः दशरथः आज्ञापयति शीघ्रं भर्तृदारकस्य रामस्य राज्यप्रभावसंयोगकारकाः अभिषेकसंभाराः आनीयन्ताम् इति अयोध्याकाण्डतः एव आरम्भः आर्य इति गौरवपूर्वकं काञ्चुकीयं सः ज्येष्ठः किल तस्य निकटे वदति महाराजः कीदृशः महाराजः देवासुरसङ्ग्रामेषु अप्रतिहतमहारथः दशरथः देवासुरसङ्ग्रामे सः स्वर्गं गत्वा उपकारं कृत्वा आगच्छति
सः पत्न्या सह गच्छति पत्न्या सह अत्र देवकार्यं कुर्मः सः तत्रैव गत्वा देव उपकारं कृत्वा आगच्छति एवं किल दशरथः तादृशः सङ्ग्रामेषु सङ्ग्रामयुद्धः एवं सत्यं सङ्ग्रामं नाम सङ्ग्रामयुद्धशब्दार्थः सङ्ग्रामेषु देवासुरयुद्धेषु अप्रतिहतमहारथः प्रतिहननं स न प्राप्तवान् अप्रतिहतः तादृशमहारथः महारथः नाम सः कदाचित् सारथिं विनापि यः युद्धं कर्तुं शक्नोति सः महारथः इति उच्यते महारथः अतिरथः इति उच्यते किल सारथिं विना न महारथः सारथिना सह सेनां विना यः युद्धं कर्तुं शक्नोति सः महारथः अतिरथः नाम सारथ्यमपि स्वयं कुर्वन् सेनां विना यः युद्धं कर्तुं शक्नोति सः अतिरथः एवं मया महारथ अतिरथयोः अयं भेदः अस्ति इति मया कुत्रचित् अवगतम् अतिरथः सारथ्यमपि स्वयं कृत्वा सः युद्धं करोति किल केवलं सारथिना सह सेनां विना सेनारहितः अपि युद्धं यः कर्तुं शक्नोति सः महारथः इति सारथ्यमपि स्वयं कुर्वन् यः युद्धं न ज्ञायते तत्र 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 उभयविधविशेषणमपि दीयते ज्ञायते अस्तु तथा अस्ति अप्रतिरथमहारथः दशरथः तादृशः दशरथः आज्ञापयति आज्ञां ददाति किमिति शीघ्रं भर्तृदारकस्य रामस्य भर्तृदारः भर्ता इति शब्देन नाटकेषु राजा उच्यते नाटकेषु न भर्ता भर्तृशब्देन भरति इति भर्ता सः नाम सामान्यलोके तावत् वयं भर्ता इति हस्बेण्ड् पतिं भर्तृशब्देन वदामः सः भरति कुटुम्बं भरति इति कृत्वा भर्ता इति शब्देन सः हस्बेण्ड् उच्यते खलु राज्यं भरति इति कृत्वा भर्ता इति शब्देन एतादृश इत्युक्तौ इन् दि काण्टेक्स्ट् आफ् किङ्ग्डम् तत्र भवनं राजभवनम् इत्यादि सीन् अस्ति चेत् तत्र भर्तृशब्देन राजा उच्यते न केवलं पतिः भर्तृदारकः दारकः नाम भर्तुः कुमारः राजकुमारः इत्यर्थः भर्तृदारकस्य रामस्य राज्यप्रभाव संयोगकारकाः राज्यस्य यः प्रभावः तादृशप्रभावेन संयोगं कुर्वन्ति के अभिषेकसंभाराः ते आनीयन्तामिति राज्यप्रभावसंयोगकारकाः नाम राज्यप्रभावेन सह संयोगम् इत्युक्तौ अफिशियल्ली राज्येन सह तं संयोजयन्ति इति अर्थः अवगतं वा पूर्वमपि सः राजकुमारः राज्यं कुर्यात् तद् रामायणे एवमेव आगतं सः युद्धं मृगयां कृत्वा लक्ष्मणेन सह आगच्छति तदा प्रतिग्रामं स्थित्वा जनानां कुशलप्रश्नादिकं कृत्वा एवम् आगच्छति इति जनाः वदन्ति किल रामायणे एवमेव अस्ति अतः सः राज्यपालनं करोत्येव पूर्वमपि राज्यपालनं नाम किं प्रजानां योगक्षेमनिर्वाहं कुर्वन्नेव अस्ति किन्तु राज्यप्रभावेन सः नियमरीत्या संयुक्तः नास्ति अतः नियमरीत्या तादृशसंयोगः कर्तव्यश्चेत् अभिषेकः कर्तव्यः अवगतं वा राज्यप्रभावसंयोगकारकाः रामस्य राज्यप्रभावसंयोगं ये कुर्वन्ति ते संयोगकारकाः के अभिषेकसंभाराः संभारः नाम सामग्रीकलापः सामग्रीसमूहः ते आनीयन्तामिति दशरथः आज्ञापयति अप्रतिहतमहारथो दशरथः आज्ञापयति इत्यन्वयः अवगतं वा महाराजः प्रतिहारी वदति आर्य महाराजः देवासुरसङ्ग्रामे श्वप्रतिहतमहारथो दशरथः आज्ञापयति भर्तृदारकस्य रामस्य राज्यप्रभावसंयोगकारकाः अभिषेकसंभाराः आनीयन्तामिति एवं किञ्चित् वाय्स् माड्युलेशन् सह यद्यत् पदम् उच्यते तत्र फीलिङ्ग्स् अपेक्षितं पदानां फीलिङ्ग्स् प्रधानमेव कथापात्रस्य कार्यम् आनीयन्ताम् अत्र अभिषेकसंभारः पट्टाभिषेको भवति इत्यत्र आह्लादः दशरथस्य वर्णनं विशेषणं क्रियते तत्र गाम्भीर्यं प्रकटनीयं महाराजः देवासुरसङ्ग्रामे श्वप्रतिरथमहारथो दशरथः आज्ञापयति तत्र गाम्भीर्यं प्रकट्य इदानीं मार्दवं प्रकटनीयं भर्तृदारकस्य रामस्य राजकुमारः किल अस्माकं रामः प्रतिहारी अपि
रामं बहुवारं दृष्टवती, हाँ। बाल्यादारभ्य दृष्टवती स्यात्, न ज्ञायते। अतः किञ्चित् वात्सल्येन वक्तव्यं। भर्तृदारकस्य रामस्य राज्यप्रभावसंयोगकारकाः अभिषेकसम्भाराः। अभिषेकसम्भारः नाम कश्चन उत्सवः, अतः उत्सवरूपेण वक्तव्यम्। अभिषेकसम्भाराः आनीयन्तामिति, तत्सर्वम् आनयन्तु इति आज्ञापितवान् इत्येवं किञ्चित् वक्तव्यं। काञ्चिकीयः भवति यदाज्ञप्तं महाराजेन तत्सर्वं सङ्कल्पितं, सम्यक् कल्पितम् इत्यर्थः। अहं पूर्वमेव सज्जीकृतवान्, भवती इदानीम् आज्ञापयति आनीयतामिति, अहं तादृशकर्मकरः भवामि यत् तत्र दशरथ आज्ञां श्रुत्वैव भवने श्रुत्वा अहम् अत्र सर्वं सज्जीकृतवान्, पश्य इति आरभते। भवती यदाज्ञप्तं महाराजेन यदाज्ञप्तं तत्सर्वं सङ्कल्पितं, सम्यक् कल्पितम् इत्यर्थः, सम्यक् सज्जीकृतं। पश्य इति उक्त्वा वदति छत्रं सव्यजनं सनन्दिपटहं भद्रासनं कल्पितं न्यस्ता हेममया सदर्भकुसुमास्तीर्थाम्बुपूर्णा घटाः युक्तः पुष्यरथश्च मन्त्रिसहिताः पौराः समभ्यागताः सर्वस्यास्य हि मङ्गलं स भगवान् वेद्यां वसिष्ठस्थितः। यद्यत् पटाभिषेकार्थम् अपेक्षितं तत्सर्वं लिस्ट्, सः तत्सर्वं सज्जीकृतवान्। छत्रं सव्यजनं, व्यजनेन सहितं छत्रं, तद् मिलित्वा अभिषेकानन्तरं तद् उपचारः कर्तव्यः। सनन्दिपटहं, नन्दिपटहः इति एकः पटः वर्तते, वाद्यविशेषः। पटः इत्युक्ते बेरिवत् किञ्चित् वाद्यविशेषः भवति, बेरी इत्यादि। स नन्दिपटहं, नन्दिपटः इति पटः विशेषः भवेत्। सनन्दिपट भद्रासनं, सिंहासनं, भद्रासने खलु भद्रपीठे निषण्णम् इति भवति किल नाम स्यात्। तद् भद्र मङ्गलपूर्णम् आसनम् इत्यर्थः। भद्रं नाम मङ्गलं, ताडयति इति वा? ओके, भद्रासनं कल्पितं। सम्यक्, भद्रासनं कल्पितं, तदपि सज्जीकृतम्। अवगतं वा? कल्पितं नाम सज्जीकृतम् इत्यर्थः। न्यस्ताः हेममयाः सदर्भकुसुमाः तीर्थाम्बुपूर्णा घटाः, कलशाः न्यस्ताः स्थापिताः, वेद्यामेव स्थापिताः इत्यर्थः। कीदृशकलशाः, कीदृशघटाः? हेममयाः, सुवर्णघटाः। सदर्भकुसुमाः, तत्र कलशम् इत्युक्तौ कलशे पूजादिकं कर्तव्यं, तत्र दर्भादिकम् अपेक्षितं भविष्यति, कुसुमादिकं। सदर्भकुसुमाः तीर्थाम्बु, तत्र नदीजलानि सप्तनदीभ्यः चतुर्भ्यः सागरेभ्यः एवं रीत्या तीर्थाम्बुपूर्णाः, तादृश अम्बुपूर्णाः घटाः अपि न्यस्ताः स्थापिताः, वेद्यां स्थापिताः सन्ति। तदेव जलम् इत्युक्तौ अम्बु नाम जलम् इत्यर्थः, तीर्थाम्बु नाम पवित्रजलं, सामान्यजलं न, तीर्थाम्बु। तदेव तदर्थमेव वदामि, नदीभ्यः तीर्थेभ्यः आनीताः अम्बवः, अम्बुनि अम्बूनि वा सङ्गृहीताः, तीर्थेभ्यः समानीतानि जलानि तीर्थाम्बु पूर्णाः घटाः, तादृशजलेन पूर्णाः घटाः सदर्भकुसुमाः न्यस्ताः स्थापिताः सन्ति। तदेव दर्भशब्देन कूर्चादिकम् उच्यते। युक्तः पुष्यरथश्च, पुष्यरथः इति रथः, रामस्य रथस्य नाम इति मन्ये। पुष्यरथः इति सः युक्तः, अथवा पुष्यनक्षत्रे सङ्कल्पितम् इति कृत्वा न ज्ञायते। पुष्यरथः इति रथः वर्तते, नाम पटाभिषेकानन्तरं नगरे इदं कर्तव्यं किल, अतः युक्तः पुष्यरथश्च। भङ्क्ति युक्तः संयोजितः, योजितः इत्यर्थः, तदेव रेडी अस्ति। युक्तः पुष्यरथश्च, तत्र अश्वाः सर्वे भवन्ति। मन्त्रिसहिताः पौराः समभ्यागताः, मन्त्रिसहिताः पौराः, नगरजनाः अपि समागताः, मन्त्रिसहिताः। इदानीं पट्टाभिषेकदिनस्य प्रातः प्रचलति कथा। मन्त्रिसहिताः पौराः समभ्यागताः, सम्यक् अभ्यागताः, अभितः सर्वासु दिक्षु विराजन्ते। अनन्तरं सर्वस्यास्य हि मङ्गलम्, इदं सर्वं मङ्गलद्रव्यम्, एतेषां मङ्गलद्रव्याणां मङ्गलप्रदः कश्चन वर्तते। कः? भगवान् वसिष्ठः। मङ्गलद्रव्याणां सर्वेषां मङ्गलप्रदाता वर्तते। अयम् आगत्य सर्वं स्पृशति चेत् इतोपि मङ्गलं भविष्यति। सर्वस्यास्य हि मङ्गलम्, अस्य सर्वस्य मङ्गलं हि सः।
कः भगवान् वसिष्ठः ब्रह्मर्षिः वसिष्ठः सामान्यो वा स एव इदानीं रामस्य अभिषेकं करिष्यति सः अपि अपेक्षितः पट्टाभिषेकार्थं तत्र सामग्री लिस्ट् मध्ये उपाध्यायमपि आनीतवान् सः भगवान् वसिष्ठः वेद्यां स्थितः छत्रं व्यजनं सर्वमपि उक्त्वा अस्य सर्वस्यापि मङ्गलं कः भगवान् वसिष्ठः आगच्छति चेत् सम्यक् भविष्यति सः भगवान् वसिष्ठोऽपि वेद्यां स्थितः वेद्यां नाम मण्डपे विराजते वसिष्ठः स्थितः प्रतिहारी यद्येवं शोभनं कृतं हो एवं वा मया सर्वं सज्जीकर्तव्यमिति चिन्तितं भवान् सर्वं सज्जीकृतवान् शोभनं कृतं वेरि गुड् वर्क् इति सा तं श्लाघते किं प्रतिहाररक्षी काञ्चकीयं वदति काञ्चकीयः हन्त भोः इदानीं भूमिपालेन कृतकृत्याः कृताः प्रजाः रामाभिधानं मेदिन्यां शशाङ्कम् अभिषिञ्चता भूमिपालेन दशरथेन प्रजाः कृतकृत्याः इदानीं कृताः प्रजाः कृतकृत्याः कृता कर्तव्यं कृतं चेत् तत्र சந்தோஷா भवति किल செய்யப்பட வேண்டியது செய்தவர்களாக ஆக்கப்பட்டார்கள் कुतः प्रजाः अपि रामस्य अभिषेकमेव वाञ्छन्ति इति वदति किल इच्छामोहि महाबाहुं रघुवीरं तदेव तथा च अस्य रामस्य अभिषेकं कुर्वता भूमिपालेन अस्तु भूमिपालेन प्रजाः कृताः सक्सेस्फुल् नाम तेषां सक्सेस् इति ते तदेव साफल्यं प्रजानां साफल्यं किं रामस्य अभिषेकः इत्येव अस्ति खलु अतः कृतकृत्यः नाम सफलः इत्यर्थः प्रजाः कृतकृत्याः कृताः नाम सफलाः कृताः ते तत्फलमेव वाञ्छन्ति रामाभिषेकरूपं फलं ते सर्वे वाञ्छन्ति अतः भूमिपालेन प्रजाः एवं कृताः कीदृशेन भूमिपालेन रामाभिधानं मेदिन्यां शशाङ्कम् अभिषिञ्चता रामचन्द्रं शशाङ्कः नाम चन्द्रः सः चन्द्रः आकाशे एकः वर्तते मेदिन्यां चन्द्रः रामः अस्माकं दर्शनस्य चन्द्र इव रामः एव वर्तते किल अत एव रामचन्द्रः शशीव प्रियदर्शनः वा समीचीनं तदेव मेदिन्यां शशाङ्कं तस्य शशाङ्कस्य नाम किं रामाभिधानं अतीव प्रियदर्शनं रूपो इति अस्ति चन्द्रकान्ताननं किन्तु चन्द्रकान्ताननम् इति तत्र अस्ति अत्र तु शशाङ्क इत्येव उच्यते चन्द्रकान्त इति मणिविशेषः अस्तु तत्र अन्यत्र प्रकरणे अन्यादृशम् उपमानम् अस्तु अत्र तु रामाभिधानं मेदिन्यां शशाङ्कम् अभिषिञ्चता अभिषेकं कुर्वता राजेन अथवा भूमिपालेन राजेन राज्ञा इति वक्तव्यं भूमिपालेन प्रजाः कृतकृत्याः कृताः इत्यन्वयः इदानीं भूमिपालेन कृतकृत्याः कृताः प्रजाः कीदृशेन भूमिपालेन अभिषिञ्चता भूमिपालेन अभिषिञ्चन्तौ अभिषिञ्चन्तः इति शत्रुप्रत्ययान्तशब्दः अभिषिञ्चता रामाभिधानं मेदिन्यां शशाङ्कम् अभिषिञ्चता भूमिपालेन प्रजाः कृतकृत्याः इदानीं कृताः इति प्रतिहारी त्वरताम् इदानीम् आर्यः इदानीं त्वरतां भवान् शीघ्रं गच्छतु काञ्चिकेयः भवती इदं त्वर्यते इदानीम् अहं वेगेन गच्छामि इति सः निर्गतः निष्क्रान्तः वा एवं निष्क्रान्तः बहिर्गतः इदानीं भवान् सर्वं सज्जीकृतवान् किल गच्छतु भवान् शीघ्रं तत्र गत्वा तिष्ठतु भवतः स्थानम् अलङ्करोतु इति अर्थे रामाभिषेको भविष्यति त्वरताम् इति सः अनुमतिं ददाति सः अपि गच्छति काञ्चिकेयः भवती इदं त्वर्यते प्रतिहारी परिक्रम्य अवलोक्य इत्युक्तौ एवं गत्वा पश्यति सर्वं सिद्धमस्ति वा एवं हस्ते एकं लिस्ट् स्थापयित्वा ओके सर्वं सः वदति तथापि सम्यक् अस्ति वा इति अनया एकवारं द्रष्टव्यम् इति रीत्या चेकिङ्ग् कृत्वा परिक्रम्य अवलोक्य इति बहुवारम् आगच्छति नाटके एकवारं स्टेज् रौण्ड् कृत्वा पश्यन्ति किञ्चित् टैमिङ्ग् यच्छन्ति कुतः एतावत्पर्यन्तं डैलाग् यत् प्रवृत्तं तत् सिङ्क् इन् कर्तव्यं जनानां मनसि अतः तद् टैमिङ्ग् दानमेव परिक्रम्य अवलोकनं तद् भवति बहुवारं नाटके भवति आर्य सम्भवक गच्छ त्वमपि महाराजवचनेन आर्यपुरोहितं यथोपचारेण त्वरय अन्यतो गत्वा सारिके सङ्गीतशालां गत्वा
नाटकीयानां विज्ञापय कालसंवादिना नाटकेन सज्जा भवता इति यावदहमपि सर्वं कृतमिति महाराजाय निवेदयामि। इदानीम् अन्ययोः द्वयोः तौ तावत् स्टेज् मध्ये मञ्चे न भवतः तथापि सम्भवकः इति कश्चन तस्य निकटे एकाम् आज्ञां ददाति। सम्भवक गच्छ, आर्य सम्भवक गच्छ, त्वमपि महाराजवचनेन इत्युक्ते राजा उक्तवान् इति उक्त्वा भवान् गत्वा वसिष्ठस्य निकटे भाषणं मा करोतु, वसिष्ठं मा आह्वयतु, राजा प्रार्थयते भवतः आगमनम् इति प्रार्थनीयं। तत् ज्येष्ठानां तथा गौरवं दातव्यं खलु। अतः महाराजवचनेन आर्यपुरोहितं यथोपचारेण तदपि तस्य आगमनार्थं यद्यद् उपचारं वसिष्ठः इत्युक्ते भवन्तः राजा आह्वयति इति न वक्तव्यं। राजा भवतां सान्निध्यं प्रार्थयते इति उपचारेण वक्तव्यं। वसिष्ठस्य निकटे सामान्यभाषणं न क्रियते। तद्वत् यथोपचारेण त्वरय, उपचारपूर्वकं वसिष्ठं त्वरय, शीघ्रीकुरु। वसिष्ठः त्वरणीयः, सः वेद्यां स्थितः, इदानीं मण्डपे किमपि एवं चिन्तयामः। अतः त्वरय, वसिष्ठस्य शीघ्रतां सम्पादय, किन्तु यथोपचारेण। राजवचनात् उपचारपूर्वकं सः शीघ्रीकर्तव्यः इति। अन्यतो गत्वा अन्यत् प्रदेशं गच्छति, नाम एकत्र स्थित्वा डैलाग् न डेलिवरी करोति, एकत्र स्थित्वा वचनानां प्रयोगं न करोति, किञ्चित् अन्यत्र गत्वा सारसिका इति काचन कर्मकरी भवेत्। सङ्गीतशालां गत्वा तस्याः आज्ञा, सङ्गीतशालां गत्वा नाटकीयानां विज्ञापय, नाटकीयाः जनाः ये सन्ति तेषां कृते विज्ञापनं कुरु। किमिति? कालसंवादिना नाटकेन, कालस्य अनुकूलं यत् नाटकं तेन सज्जाः भवता इति। यावदहमपि सर्वं कृतमिति, अहमपि किं करिष्यामि, सर्वं कृतं सर्वं सिद्धम् इति महाराजाय निवेदयामि। कालानुकूल इति अर्थः। कालसंवादिना व्याख्याने किम् अस्ति? नास्ति किमपि। नाटकीयानाम् इति, नाटकीयानां नाटक तदेव काल औचित्यं पुरस्कृत्य कालसंवादिना नाटकेन इति। यावदहमपि सर्वं कृतं, सर्वं राजा यद्यद् उक्तवान् तत्सर्वं सज्जीकृतवती अहम् इति महाराजाय निवेदयामि, महाराजस्य निकटे निवेदयामि इति निष्क्रान्ता। ततः प्रविशति अवदातिका, वल्कलं गृहीत्वा अवदातिका इदानीं प्रविशति। तदा श्वः पश्यामः। अवदातिका इति किञ्चित् कथापात्रम्, अतः श्वः पठामः। मङ्गलश्लोकः। सीता भवः पातु सुमन्त्रतुष्टः, स्वीकुर्वन्तु। पातु सुमन्त्रतुष्टः सुग्रीवरामः सह लक्ष्मणश्च गणार्यप्रतिमश्च देव्या विभीषणात्मा भरतोऽनुसर्गम्